हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहमजानि गर्भधा त्वमजासि गर्भधाम गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्तृष्णिहा ककुप्शोचिभिः साम्यन्तुत्वा द्विपदा जाश्चतुष्पदा स्त्रीपदा जाश्च खट्पदाः विछन्दा जाश्च सछन्दाः शोचिभिः साम्यन्तुत्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारेखयः सप्तदेव्याः पूर्वेकां पन्था मनोदृश्य धीरा अन्वालेभिरे रथियो नरस्मिन् जजाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति ज्योतिरेकान्तन्वे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनि क्षीणो जग्ने कृणवन्ति विदधे क्षुधीराः जदपूर्वं जक्षमन्तः प्रजानान्तन्वे मनः शिवसङ्कल्पमस्तु जतप्रज्ञानमुत चेतो धृतिश्च जज्योतिरन्तरमृतं प्रजासु जस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्द्रिचः सामजजो गुंहि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तरुं सर्वमोतां प्रजानान्तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वान्निवजन्मनुख्याने नीयते भीसुरभिर्वाजिन इव प्रतिष्ठां जदजिरां जविष्टां तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ